कल्वकुंट चंद्रशेखरराव नामधेयस्य धर्मपत्नी शोभानाम्नीं तारक रामाराव नामधेयस्य धर्मपत्नी सह कुटुंबानां शैलिमा नाम्नीं सह कुटुंबानां क्षेमस्थैर्य धैर्य आरोग्य ऐश्वर्याभिवृद्ध्यर्थं श्री मठाधर रामचंद्र स्वामी अनुग्रह सिद्ध्यर्थं अष्टोत्तरनामार्चन पूजां करिष्ये। मर्जनं भवबीजानामर्जनं सुखसंपदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिस्तदा विजयते रामं रमेशं भजे रामेणाभिहताविषादगजमो रामाय तस्मै नमः। रामान्नास्य परायणं वरदं रामस्य दासोऽस्म्यहं रामे चित्तलये सदा भवते। ओ राम श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने छायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः आर्चन समर्पयामि अस्तयोः अर्घ्यं समर्पयामि। विष्णुचित्तधनोजाये गोदाये च मनोतीष्णः इल्लोण्ण समयगुडु मंगलाशासन परैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मंगलम्। చూడండి ఒకసారి సినిమా చూడు